तदर्थमपि गन्तव्यं वर्तते, अतः स्वल्पं पाठं कृत्वा गच्छाम्यहं। भवतु। इदानीम् अत्र श्लोके मुनित्रयं प्रथमं मङ्गलाचरणं करोतु। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवम् अत्र श्लोके मङ्गलाचरणश्लोके मुनित्रयं नमस्कृत्य इत्यादि समीचीनम् इत्युक्तवन्तः। एवं तदुक्तिः परिभाव्य च इत्यपि समीचीनम् इत्युक्तवन्तः। तत्र एवं रीत्यापि व्याख्यानं कर्तुं शक्यते। तदुक्तिः परिभाव्य च इत्यत्र यद्यपि वयम् एवम् उक्तवन्तः, किमिति परौ भुवे अभुवोऽवज्ञाने इति सूत्रेण अत्र अवज्ञाने अर्थे एव भूधातोः परि उपसर्गे तति घञ् प्रत्ययः भवति इति वचनात् अन्यस्मिन् अर्थे अपि विद्यते इति ज्ञायते इति व्याख्यानं कृतम्। यदि तु केचन आग्रहं कुर्वन्ति चेत् नैव भोः तत्र परि उपसर्गकभूधातोः अनादरः इत्येव अर्थः इति यदि वदन्ति तर्हि अनादरः इत्यर्थमेव स्वीकुर्मः। एवं वा? अनादरः इत्येव अर्थः विद्यते इत्यपि स्वीकर्तुं शक्यते। तर्हि तदुक्तिः परिभाव्य च इत्यस्य कः अर्थः? मुनित्रयाणाम् उक्तिः परिभाव्य तिरस्कृत्य इत्यर्थः भवति वा इति चेत् तत्र न तथा अर्थः। इदानीं तत्र तदुक्तिः परिभाव्य च इत्युक्ते तत् नाम तत्र किं स्वीक्रियते इत्युक्ते मुनित्रयः के वर्तन्ते? पाणिनिकात्यायनपतञ्जलयः। तेषां प्राक् अर्थात् तेषामपि प्राचीनाः ये वर्तन्ते, तेषामपि अर्थात् वैयाकरणसिद्धान्ते केचन प्राचीनाः सन्ति खलु। प्राचीनानां मतं समीचीनं नास्ति, मुनित्रयाणां मतम् एव समीचीनं वर्तते इति कृत्वा अयं ग्रन्थः आरभ्यते। अतः तदुक्तिः इत्युक्ते प्राचाम् उक्तिः, अर्थात् मुनित्रयापेक्षया ये प्राचीनाः सन्ति तेषाम् उक्तिः परिभाव्य अनादृत्य अर्थात् तिरस्कृत्य इत्यभिप्रायः। एवमपि व्याख्यानं कर्तुं शक्यते इत्यर्थः। एवम् अवगतं वा? यदि तु परिभाव्य इत्यस्य अन्यः अपि अर्थः विद्यते इति स्वीकर्तुं शक्यते तर्हि नास्ति समस्या। यदि तु आग्रहं करोति चेत् परिभाव्य इत्यस्य नैव भोः तिरस्कृत्य इत्येव अर्थः कोशादिषु उक्तः इति आग्रहं कुर्वन्ति, तदा एवं व्याख्यातुं शक्नुमः। किमिति? तदुक्तिः इत्यस्य तत् नाम मुनित्रयापेक्षया ये प्राचीनाः सन्ति तेषाम् उक्तयः ताः तदुक्तिः परिभाव्य तिरस्कृत्य अयं ग्रन्थः विरच्यते इत्यभिप्रायः। एवं समीचीनं भवति वा इदानीम्? आम्। अनन्तरं पश्यामः, तत्र अन्ते तावत् विरच्यते इति लट्लकारस्य प्रयोगं कृतवान्। लट्लकारः तावत् तदा एव भवति वर्तमाने लट् इति सूत्रस्य सत्वात् वर्तमानार्थके लट् भवति वर्तमानकाले। परन्तु ग्रन्थस्य मङ्गलाचरणकाले तावत् नास्ति ग्रन्थः। इयं विरच्यते इति तत्र किं वक्तव्यम्? उत्तरकाले अर्थात् आगामिकाले रचनं क्रियते इति विरचिष्यते इति खलु वक्तव्यम्। एवं खलु? लृट्लकारस्य प्रयोगः अथवा किं लृट्लकारस्य वा एवं लृट्लकारस्य एवं भविष्यकाल धातुः लकारः वर्तते खलु। भविता भवितारो भवितारः कः लकारः सः? लुट्लकारः। लृट्लकारः एवं लुट्लकार अस्य प्रयोगः कर्तुं शक्यते। परन्तु तत्र विरच्यते इति वर्तमानकालिक लट्लकारस्य प्रयोगः कथं कर्तुं शक्यते इति चेत्
तत्र कश्चन काचन परिभाषा वर्तते अथवा वार्तिकं वर्तते इति मन्यताम्। तत्र किमिति चेत् वर्तमानसामीप्याद्वर्तमानवद्वा अथवा वर्तमानव्यपदेशः इति। वर्तमानसामीप्यात् यस्याः क्रियायाः वर्तमानसामीप्यं भवति चेत् तदा वर्तमानलकारस्य प्रयोगः अपि कर्तुं शक्यते इति कश्चन वार्तिकः वर्तते। तथा च अत्र इदानीं दीक्षितमहोदयः प्रतिज्ञां कृत्वा उत्तरकाले एव ग्रन्थस्य आरम्भं करोति। वर्तमानकालस्य सामीप्यं वर्तते तत्र, अतः तत्र वर्तमानलकारस्य प्रयोगः साधुरेव इति मन्तव्यम्। एवं वा, अवगतं वा? भवतु। अनन्तरम् अयं प्रश्नः उदेति, भोः अस्माकं शास्त्रे तावत् एवं वर्तते, सम्बन्धश्चाधिकारी च विषयश्च प्रयोजनं। कारिका एषा। सम्बन्धश्चाधिकारी च विषयश्च प्रयोजनं विनानुबन्धं ग्रन्थादौ मङ्गलं न प्रशस्यते इति। एवञ्च अस्य अयम् अभिप्रायः भवति, एवं जिज्ञासा भवति, मङ्गलाचरणं प्रशंसाम् अर्हति। मङ्गलाचरणं प्रशंसाम् अर्हति यदा यत्र इत्युक्ते मङ्गलाचरणे एव अनुबन्धचतुष्टयस्य निर्देशः यदि कुर्वन्ति चेत् तदा एव मङ्गलाचरणं प्रशंसार्हं भवति, प्रशंसाम् अर्हति। अर्थात् तादृशमङ्गलाचरणं बहु विशिष्टं मङ्गलाचरणम् इति कथ्यते सर्वैः अपि। परन्तु अत्र श्लोके तावत् दीक्षितमहोदयः अनुबन्धचतुष्टयं नोक्तवान्। तथा च कथम् इदं मङ्गलाचरणं प्रशंसाम् अर्हति इति चेत् तत्र कुतः इत्युक्ते कारिकापि एवमेव वक्ति, सम्बन्धश्चाधिकारी च विषयश्च प्रयोजनं विनानुबन्धं ग्रन्थादौ मङ्गलं न प्रशस्यते इति। मङ्गलं तदा न प्रशस्यते विना अनुबन्धं ग्रन्थादौ। ग्रन्थस्य आदौ अनुबन्धं विना, अनुबन्धं नाम सम्बन्धश्च अधिकारी च विषयश्च प्रयोजनम् इति। तथा च एतेषाम् अनुबन्धचतुष्टयानाम् अभावे तादृशं मङ्गलं न प्रशस्यते, प्रशंसां न अर्हति इत्यभिप्रायः। एवञ्च अत्र कथम् अस्मिन् ग्रन्थे मङ्गलाचरणम् अर्थात् ग्रन्थ अध्ययनप्रवृत्तिप्रयोजनादि चतुष्टयम् अत्र ग्रन्थे किं भवति वा इति प्रश्नः जागर्ति। कस्मिन्नपि कार्ये कस्यचित् प्रवृत्तिः भवति चेत् तदा एव भवति यदा तस्य पुरुषस्य इदं मत्कृतिसाध्यम्, इदं मदिष्टसाधनम्, इदं मदनिष्ट अजनकम् इति ज्ञानत्रयं भवति चेत्, एतादृशज्ञानत्रयम् अर्थात् इदं मत्कृतिसाध्यम् अर्थात् मत्प्रयत्नेन साध्यं भवति, अस्य ग्रन्थस्य अध्ययनं मत्कृतिसाध्यम् अर्थात् मत्प्रयत्नेन साध्यं भवति इति। अनन्तरम् इदं मदिष्टसाधनम् अर्थात् मम इष्टं वर्तते, अस्य ग्रन्थस्य अध्ययनं मम इष्टं वर्तते इति वा। एवमेव इदं मदनिष्ट अजनकम्, अनिष्टं न जनयति इदम् इति ज्ञानत्रयं भवति चेत् तदा एव प्रवृत्तिः भवति। तथा च विषयादि अनुबन्धचतुष्टयज्ञानेन तत् सम्भवति। एवं खलु, विषयादि अनुबन्धचतुष्टयज्ञानेन तत् सम्भवति। तथा च विषयादि अनुबन्धचतुष्टयम् अत्र ग्रन्थे किं भवति इति प्रश्नः जागरूकः भवति। एवं खलु। तथा च अनुबन्धचतुष्टयज्ञानम् आवश्यकं भवति इति
प्रश्नः तदवस्थः एव भवति। अतः तत्र एवं व्याख्यातुं शक्यते किमिति मुनित्रयम् इत्यादि मङ्गलश्लोकेन विषयादि अनुबन्धचतुष्टयलाभः अपि भवति इति वक्तुं शक्यते। कथं तत्र पश्यतु। आरम्भे इयं वैयाकरणसिद्धान्तकौमुदी विरच्यते इति कथनेन ग्रन्थे विषयाः के इति उक्तवन्तः। अर्थात् वैयाकरणसिद्धान्तकौमुदी इति पदस्य प्रयोगेन वैयाकरणसिद्धान्ताः एव विषयाः भवन्ति इति ज्ञायते। एवं खलु? वैयाकरणसिद्धान्ताः एव विषयाः भवन्ति इति ज्ञायते। एवं वैयाकरणसिद्धान्तकौमुदी इति पदप्रयोगेनैव प्रयोजनमपि ज्ञायते। कथं? वैयाकरणसिद्धान्तकौमुदी इत्यत्र सिद्धान्तस्य ज्ञानमेव प्रयोजनं खलु। तथा च कौमुदी नाम चन्द्रिकावत् इत्युक्तवन्तः। चन्द्रिकावत् इत्युक्ते चन्द्रिका यथा ज्ञानं जनयति तद्वत् इयं कौमुदी अपि ज्ञानं जनयति। कस्य ज्ञानं? सिद्धान्तस्य ज्ञानं। तथा च सिद्धान्तज्ञानमेव प्रयोजनम् इति प्रयोजनमपि उक्तं भवति। एवम् अवगतं वा? अनन्तरं तत्र विषयप्रयोजनयोः ज्ञानम् अभवत्। इदानीम् अत्र एवमेव अधीतलघुकौमुद्यादिग्रन्थः एवं वैयाकरणसिद्धान्तजिज्ञासुः अस्य शास्त्रस्य अधिकारी भवति इति अधिकारी अपि उक्तः एव। एवं खलु? कः अत्र प्रवृत्तिं कः करोति? भवादृशाः छात्राः एव कुर्वन्ति अत्र प्रवृत्तिं। कुतः इत्युक्ते भवादृशाः छात्राः एव लघुसिद्धान्तकौमुदीम् अधीत्य अनन्तरं वैयाकरणसिद्धान्तकौमुद्यां जिज्ञासा अपि वर्तते भवताम्। अतः कौमुद्यादिग्रन्थः एवं वैयाकरणसिद्धान्तजिज्ञासुः कः भवति? सः एव अधिकारी भवति इत्यभिप्रायः। एवं विषयः वर्तते, एवं ग्रन्थः अपि वर्तते। ग्रन्थस्थविषयं प्रतिपादयति चेत् तथा च ग्रन्थः विषयं प्रतिपादयति। ग्रन्थः विषयं प्रतिपादयति चेत् विषयः प्रतिपाद्यः भवति। तथा च प्रतिपाद्यप्रतिपादकभावः सम्बन्धः अपि विषयग्रन्थयोः अपि वर्तते इति ज्ञातुं शक्यते। एवमेव सर्वत्रापि एवमेव वक्तुं शक्यते। अर्थात् सम्बन्ध यथा योग्यं सम्बन्धः अपि कल्पनीयः भवति। एकं सम्बन्धम् उक्तवान् अहम्। अत्र विषयग्रन्थयोः सम्बन्धः प्रतिपाद्यप्रतिपादकभावः भवति। प्रयोजनविषययोः तावत् प्रयोज्यप्रयोजकभावसम्बन्धः भवति इत्यादिरूपेण कथयितुं शक्यते। तथा च अत्र अनुबन्धचतुष्टयं वर्तते इति प्रतिपादितवान् एव दीक्षितमहोदयः इति कृत्वा इदं मङ्गलाचरणं प्रशंसाम् अर्हति इत्यभिप्रायः। अवगतं वा? एवं? नैव, मम पाठः समाप्तः इदानीं। समाप्तः इदानीं। भवतु अद्यालं भवतु। व्यासाय भवनाशाय हृद्याय शुद्धविद्याय